ओम मुनित्रयं नमस्कृत्य तदुक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तदेकवारं स्मरामः। गतः पाठः अस्माकं सप्तमः पाठः आसीत्। द्वन्द्वप्रकरणे वयं स्मः, द्वन्द्वसमासप्रकरणे। अस्माभिः तत्र अध्वर्युक्रतुरनपुंसकम् इति सूत्रस्य प्रत्युदाहरणविचारः कृतः। अध्वर्युक्रतुः किम्, इषु वज्रौ सामवेदे विहितौ अनपुंसकम् किम्, राजसूयवाजपेये अर्धर्चादी एवं रीत्या तत्र उदाहरणानि प्रत्युदाहरणानि दृष्टानि। तदनन्तरम् अध्ययनतो विप्रकृष्टाख्यानाम् इति सूत्रम्, तस्य सूत्रस्य च पदक्रमकम् इति उदाहरणं दृष्टम्। वैयाकरणनैरुक्तम् इति चापि अन्यदपि उदाहरणं दृष्टम्। ततः परम् अस्माभिः सूत्रमारब्धम् जातिरप्राणिनाम् इति। जातिरप्राणिनाम् इत्यस्मिन् सूत्रे तत्र विचारः प्रचलति। सूत्रस्य अर्थः अस्माभिः दृष्टः। प्राणिवर्जित जातिवाचिनां द्वन्द्वे एकवत् इति। धाना शष्कुली प्राणिनां तु विशूद्राः, तत्र उदाहरणं धाना शष्कुली इति दृष्टं, धाना शष्कुली इति। प्राणिनां तु एषा व्यवस्था नास्ति इति कृत्वा तत्र तु क्षूद्राः इति इतरेतरयोगद्वन्द्वः एव, समाहारः न भवति एकत्वाभावात्। अग्रे द्रव्यजातीयानामेव भवति इत्यपि प्रतिपादितम्। नाम गुणजातीयाः ये वर्तन्ते तेषाम्, अपि च क्रियाजातीयाः ये वर्तन्ते तेषां न भवति। गुणजातीयाः यथा रूपरसौ इति, अपि च क्रियाजातीयाः ये वर्तन्ते गमनाकुञ्चने तेषामेव इदं भवति, न तु द्रव्यजातीयानां धानाशष्कुल्यादीनां नैव, द्रव्यजातीयानामेव इदं भवति धानाशष्कुली इत्यादीनां, गुणजातीयानां रूपरसौ इत्यादीनां, क्रियाजातीयानां गमनाकुञ्चने इत्यादीनां च इदं न भवति इति अस्माभिः एतावान् विषयः गतपाठे चर्चितः। तत्र अग्रिमस्य विचारस्य पूर्वपक्षः अपि अस्माभिः दृष्टः। पूर्वपक्षः अस्माभिः पुनः अद्य आवर्तनीयः, तस्य एकवारम् उपस्थापनं पुनः कर्तव्यं, ततः सिद्धान्ते प्रवेष्टव्यम्। किमुक्तं, ननु बदर्याः फलानि बदराणि, आमलक्याः फलानि आमलकानि, फले लुकु इति विकारवृत्त्यस्य लुकि, लुक्तद्धितृकिति स्त्रीप्रत्ययस्य लुकु, फलत्वव्याप्य जातिविशेषवाचिनौ एतौ। कौ न बदराणि इति फलाय यः व्यवहारः क्रियते, आमलकानि इत्यपि फलविशेषाय यः व्यवहारः क्रियते, तत्र विद्यमानदौ शब्दौ बदर आमलक इत्येतौ जातिवाचिनौ स्तः। ततः बदराणि चामलकानि च, बदराणि च आमलकानि च इति बदरामलकानि कथं रूपद्वयम्, बदरामलकानि इति रूपद्वयं कथम्, अपेक्षितम् उभयमपि रूपं वर्तते। अतः तत्र एकस्य रूपस्य प्राप्तौ सति, नाम तत्र जातित्वम् अनयोः वर्तते इति जानीमः। अतः जातिरप्राणिनाम् इत्यनेन सूत्रेण प्राणिवर्जितयोः अनयोः द्वन्द्वे एकवद्भावात् बदरामलकम् इति तु सिद्ध्यति सत्यम्, परन्तु बदरामलकानि इति प्रयोगः कथं सिद्ध्येत् इति जिज्ञासायाम् तत्र समाधानम् उक्तम्। किमुक्तम् पश्यन्तु। जाति प्राधान्ये
एव अयम् एकवद्भावः इति। नाम जातेः यत्र प्राधान्यं भवति तत्र एषः एकवद्भावः भवति। प्रकृते अस्माभिः फलत्वव्याप्य जातिविशेषवाचिनौ यौ शब्दौ दृष्टौ कौ बदर इति शब्दः अपि च आमलक इति शब्दः। एतयोः जातिप्राधान्यं यदि स्वीक्रियते, जातेः प्राधान्यं यदि स्वीक्रियते, तदा जातिरप्राणिनामित्यनेन सूत्रेण एकवद्भावः भवति, क्लेशः नास्ति। यदा अत्र विद्यमानस्य जाति फलत्वव्याप्य जातिविशेषस्य प्राधान्यं न स्वीक्रियते, अप्राधान्यं भवति। जातित्व प्राधान्यं यदा न स्वीक्रियते अपि तु व्यक्तित्व प्राधान्यमेव यदा स्वीक्रियते, तदा तत्र इतरेतर योगद्वन्द्वः अपि सम्भवति। तच्च तच्च नाम जातेः अप्राधान्यं कथं सम्भवति इत्यपि अग्रे वदिष्यति। पंक्तिः मूले एव अस्ति, अधुना सामान्येन द्रष्टुं शक्यते। द्रव्यविशेषविवक्षायां तु बदरामलकानि इति। नाम जातेः यदा अप्राधान्ये सति द्रव्यविशेष विवक्षा एव यदा क्रियते, जातेः विवक्षा न क्रियते, द्रव्यविशेष विवक्षा एव क्रियते, तदा जातेः अप्राधान्यत्वात् द्रव्यस्य प्राधान्यत्वात् तत्र जातिरप्राणिनाम् इत्यस्य प्रवृत्तिः न भवति, अपि तु तत्र इतरेतर योगद्वन्द्वः एव भवति। एकवद्भावात् समाहारः न भवति, इतरेतर योगद्वन्द्वः एव भवति इति उच्यते। तदा बदरामलकानि इत्यपि प्रयोगः भवति इति। अतः एवं रीत्या लाघवेन अवगमनाय तु अत्र क्लेशः नास्ति। नाम जातेः प्राधान्यं यस्मिन् पक्षे अस्माभिः स्वीक्रियते तस्मिन् पक्षे जातिरप्राणिनाम् इत्यस्य सूत्रस्य प्रवृत्तिः भवति, एकवद्भावः भवति, समाहारद्वन्द्वः भवति, अयं प्रयोगः सिद्धः भवति। परन्तु यत्र द्रव्यविशेषविवक्षा एव भवति, जातित्वस्य विवक्षा न भवति, तत्र जातिरप्राणिनाम् इत्यस्य सूत्रस्य प्रवृत्तिर्न भवति, तत्र इतरेतर योगद्वन्द्वः एव भवति। अतः तत्र बदरामलकानि इति प्रयोगः सिद्ध्यति। परन्तु द्रव्यवाचकत्वं तस्य स्यात्। नाम यस्य इतरेतर योगः वक्तव्यः अथवा यस्य जातेः अविवक्षा कर्तव्या, द्रव्य विशेष विवक्षा च कर्तव्या, तस्य द्रव्यत्वमपि स्यात् तस्य पदार्थस्य। एतादृशीं व्यवस्थां तत्र वयम् अन्यत्र न कर्तुं शक्नुमः यत्र द्रव्यत्वं न लभ्यमानम् अस्ति। भवतु तर्हि जातिप्राधान्यं कथम्, अपि च द्रव्यविशेषविवक्षा च कथम्। जातिप्राधान्ये सति द्रव्यविशेष विवक्षा अथवा द्रव्यविशेषत्वं न स्वीक्रियते, जातेः एव प्राधान्यं स्वीक्रियते। अपि च द्रव्यत्वपक्षे द्रव्यत्वविशेषविवक्षायाम् अथवा द्रव्यविशेषविवक्षायां कथं तत्र जातेः प्राधान्यं नान्तर्भवति इति अस्माभिः इदानीं युक्त्या अग्रे पठनीयम् अस्ति। तत्र व्याख्याता इतः अग्रे करिष्यमाणे विवरणे एतद्विषयद्वयमेव बोधयन्नस्ति। नाम जातेः प्राधान्यं कथं, द्रव्यविशेषविवक्षायां जातेः अप्राधान्यं कथं। यतः प्राधान्ये सत्येव जातिरप्राणिनाम् इति सूत्रस्य प्रवृत्तिः, अप्राधान्ये सत्येव तस्य अप्रवृत्तिः। अप्राधान्ये सति जातित्वमेव यदा न तिष्ठति तदा, अथवा जातित्वमेव यदि न स्वीक्रियते तदा जातिरप्राणिनाम् इत्यस्य सूत्रस्य प्रवृत्तिरेव न खलु भवति। अतः तत्र
एतद् विषयद्वयमपि इदानीम् अस्माभिः क्रमशः पठनीयं वर्तते। तत्र जातिप्राधान्यत्वस्य अवगमनं यदि सूक्ष्मतया जातं तर्हि जातेः अप्राधान्यस्य विषये अपि तत्र सहजतया एव स्पष्टता भविष्यति। भवतु, कथयति अग्रे। जाति प्राधान्य इति पंक्तिः पठिता मूले अस्माभिः। अग्रे आयान्तु। व्यक्तिविशेष व्यक्तिविशेषानादरेण सकल तत्तद्व्यक्त्यनुस्यूत जाति विवक्षायाम् इत्यर्थः। नाम जाति प्राधान्यम् इत्यस्य अर्थं बोधयन् अस्ति। जाति प्राधान्यं नाम तस्य स्वारस्यं किम्? नाम व्यक्तिविशेषानादरेण कस्यचित् पदार्थविशेषस्य अथवा द्रव्यस्य अथवा घटादिकस्य तत्र जातिः अपि भवति, व्यक्तिः अपि भवति। समीचीनं। तर्हि तत्र कथयति व्यक्तिविशेषानादरेण, नाम यत्र व्यक्तिः न परिगण्यते, व्यक्तेः अनादरः क्रियते। अनादरः नाम परिगणनं न क्रियते, अथवा व्यक्ति विवक्षा न क्रियते, अपितु जाति विवक्षा एव क्रियते। जातेः एव प्राधान्यत्वेन यत्र यस्मिन् पक्षे स्वीकारः क्रियते। सकल तत्तद् व्यक्त्यनुस्यूत जाति विवक्षायाम् इत्यर्थः। तत्तद् व्यक्ति नाम तत्तद् व्यक्तयः यः वर्तन्ते, तत्तद् व्यक्तिषु सा जातिः अनुस्यूततया भवत्येव खलु। यथा घटाः सन्ति, व्यक्तयः सन्ति, तासु व्यक्तिषु जातिः भवति। एवमेव पटः अस्ति अथवा यत्किमपि, पृथ्वी वर्तते, भवनम् अस्ति, इष्टिका अस्ति, दूरवाणीयन्त्रम् अस्ति, किमपि तत्तद् व्यक्तिषु जातेः अनुस्यूततया उपस्थितिः भवति। अतः सकल तत्तद् व्यक्ति अनुस्यूत जाति विवक्षायाम् इति तत्र अर्थः वर्तते। कस्य? जाति प्राधान्ये एव अयम् एकवद्भावः, जाति प्राधान्ये एव इति वाक्यस्य अयम् अर्थः। जाति प्राधान्यस्य विवक्षा तस्य अथवा व्यक्तेः प्राधान्य, जातेः प्राधान्यम् अथवा व्यक्तेः प्राधान्यम् इति विवक्षानुसारम्। समीचीनम्। अग्रे कथयति घटमानय इत्यादौ हि घटादिशब्दानां घटम् आनय इति प्रयोगः। तत्र घटादिशब्दानाम् आकृत्यधिकरणन्यायेन घटत्वात् जातिः इत्यर्थः, घटत्वात् जातिः अर्थः खलु। नाम अत्र एतादृश प्रयोगेषु, घटम् आनय इत्यादिषु प्रयोगेषु घटादयः ये शब्दाः वर्तन्ते, घटादिशब्दानाम् आकृत्यधिकरणन्यायेन तत्र घटत्वादि जातिः अर्थः भवति। केषाम्? घटादि शब्दानां। घटमानय इत्यादौ विद्यमानानां घटादीनां शब्दानां। कुतः? यतः आकृतिः अधिकरणं भवति, अर्थात् आकृतिः आधारभूतः भवति कस्याः? तस्याः जातेः, तस्याः जातेः। अतः एतादृशेषु प्रयोगेषु तत्र घटादिशब्दानां यः अर्थः भवति सः अर्थः नाम घटादिजातिः, घटत्वादि जातिः इति अर्थः भवति घटमानय इत्यादिषु। समीचीनम्। अग्रे कथयति जातेश्च निराश्रयायाः उपस्थित्यसम्भवात्। नाम गतवाक्ये किमुक्तं? नाम घटे घटत्वजातिः या वर्तते तस्याः जातेः अधिकरणं नाम आश्रयः कः वर्तते इति चेत् घटे विद्यमाना आकृतिः अथवा तत्र घटरूपिणी या व्यक्तिः वर्तते अथवा घटः इति या आकृतिः वर्तते सा आकृतिः अथवा घटे घटरूपिणी या व्यक्तिः वर्तते सा आश्रयरूपा भवति। कस्याः इत्येतत् जातेः। तर्हि किं कथयति? जातेश्च निराश्रयायाः उपस्थित्यसम्भवात्। यावत् पर्यन्तं जातेः
आश्रयः कश्चन आधारः न लभ्यते, अधिकरणं न लभ्यते, तावता तस्याः उपस्थितिः न भवति। घटमानय इत्यादौ घटस्य आनयनं केवल जातिद्वारा एव न सम्भवति, व्यक्तिरपि तत्र अपेक्षिता अथवा आकृतिः अपि तत्र अपेक्षिता। समीचीनं। किं कथयति? जातेश्च निराश्रयायाः उपस्थित्यसम्भवात् आश्रयभूत व्यक्त्याकाङ्क्षायां, आश्रयभूता का वर्तते? घटत्वजातेः आश्रयभूता का वर्तते इति चेत् व्यक्तिः, घटगतव्यक्तिः। अतः व्यक्त्याकाङ्क्षायां व्यक्तेः आकाङ्क्षायाम् अविशेषात् कृत्स्नाप्युपस्थिता। अतः अविशेषात् तत्र कृत्स्नापि नाम समग्रतया तत्र कृत्स्नापि उपस्थिता। का उपस्थिता इत्येतत् जातिः उपस्थिता। एवं खलु वाक्यम् एवमेव खलु आरब्धं, जातेश्च निराश्रयायाः उपस्थित्य सम्भवात् आश्रयभूत व्यक्त्यकाङ्क्षायां कृत्स्नापि उपस्थिता। नो कृत्स्नापि तत्र उपस्थिता भवति जातिः। केषु कासु व्यक्तिषु इति तत्र कथयति अग्रे। तत्र घटमानय इत्यादि प्रयोगेषु जातेः अतीतानागत वर्तमान कृत्स्न व्यक्तीनाञ्च क्रियान्वय असंभवात् व्यक्ति विशेषमेव कंचिदादाय क्रिया विश्राम्यति। घटम आनय इत्यत्र कर्मरूपः वर्तते घटः, आनय इति काचित् क्रिया वर्तते। एवं खलु घटमानय इत्यादिषु प्रसंगेषु आनयनं कस्य भवति इत्येतत् घटरूपिणी या व्यक्तिः वर्तते तस्याः आनयनं भवति। एवं खलु। अतः इत्यादि प्रयोगेषु जातेः अतीतानागत वर्तमान कृत्स्न व्यक्तीनाञ्च, जातेः अतीतानागत जातेः इति एकः विषयः। अत्र किञ्चित् नाम वाक्यस्य योग्यतावशात् जातेः इति एकं तत्र अर्धविरामं संस्थाप्य वाक्यम् अवगन्तव्यम्। घटमानय इत्यादि प्रयोगेषु जातेः नाम जातिः या वर्तते तस्याः अपि च अतीत अनागत वर्तमान कृत्स्न व्यक्तीनाञ्च, नाम तत्र घटादिषु वर्तते या व्यक्तिः अथवा घट आदिशब्देन तत्र अन्येपि तत्र पदार्थाः ग्राह्याः, अन्याः अपि तत्र व्यक्तयः ग्राह्याः। अतीतानागत वर्तमान कृत्स्न व्यक्तीनां नाम समग्राः अपि याः व्यक्तयः वर्तन्ते व्यक्तीनाञ्च क्रियान्वया संभवात्, नाम क्रियायाम् अन्वयस्य असम्भवः भवति। नाम सर्वासाम् अपि व्यक्तीनां क्रियायां तत्र अन्वयः न भवति, अन्वयस्य नाम सम्बन्धो न भवति, असम्भवात् व्यक्तिविशेषमेव कञ्चिदादाय, कञ्चित् एकं व्यक्तिविशेषमादाय क्रिया विश्राम्यति। नाम घटम आनय इत्यत्र विद्यमाना या क्रिया वर्तते तस्याः क्रियायाः तत्र विश्रामः भवति इति कथयति। इदमेव च जातेः प्राधान्यम् तत्तज्जात्याश्रय सकल तत्तद व्यक्तिबोधकत्वात्मकम् इति। नाम सा जातिः सर्वासु अपि व्यक्तिषु तिष्ठति, अपि च तया एकया जात्या सर्वासामपि व्यक्तीनां बोधः जायते। तत्तज्जात्याश्रय सकल तत्तत् व्यक्तिबोधकत्वात्मकम्, नाम एका जातिः, सा जातिः सर्वासु अपि व्यक्तिषु अतीतानागत वर्तमान कृत्स्न व्यक्तयः याः वर्तन्ते तासु सर्वासु अपि व्यक्तिषु सा तिष्ठति। तत्तद् यस्मिन् नाम यद् अधिकरणं तस्याः जातेः वर्तते, यः आधारः तस्याः जातेः वर्तते, तस्य कृत्स्नस्यापि आधारस्य बोधं जातिः कारयति अथवा करोति। अतः एतादृश नाम एकत्वे सत्यपि जाति द्वारा बहूनां व्यक्तीनां तत्र बोधकत्वं यद् वर्तते तद् जातेः प्राधान्यं भवति इति। अग्रे किं कथयति तत् पश्यामः। घटाः शुक्लाः इत्यादि प्रयोगेषु
घटाः नीलाः वा घटाः शुक्लाः वा इति किमपि घटाः शुक्लाः इत्यादि प्रयोगेषु पदान्तर समभिव्याहारादिवशात् पदान्तर अन्यस्य पदस्य निवेशवशात् व्यक्तिविशेषान् एव जातिः उपस्थापयति इति जातेः अप्राधान्यम् इति नाम एतादृशु प्रयोगेषु घटमानय इत्यत्र एकः विचारः कृतः तत्र जातेः प्राधान्यं कथं भवति इति अस्माभिः दृष्टम् तत्र जातेः प्राधान्यं कुतः स्वीकृतमिति चेत् एका जातिः सकलव्यक्तिषु तिष्ठति सर्वासामपि व्यक्तीनां बोधं कारयति तत्र सहस्रशः व्यक्तयः वा कोटिशः अथवा लक्षशः व्यक्तयः वा स्युः तासां केवलया एकया जात्या बोधे कार्यते सति तस्याः प्राधान्यं युक्त्या पूर्वं प्रतिपादितम् समीचीनम् घटाः शुक्लाः इत्यादि प्रयोगेषु पदान्तर समभिव्याहारादिवशात् तत्र घटाः शुक्लाः इत्यत्र अन्यत् पदं नाम पदान्तरम् अन्यस्य कस्य पदान्तरस्य समभिव्याहारः वर्तते शुक्लाः इति पदस्य समभिव्याहारः नाम प्रयोगः वर्तते तत्र वशात् व्यक्तिविशेषान् एव जातिः उपस्थापयति तत्र व्यक्तिविशेषान् एव जातिः उपस्थापयति नाम यः शुक्लः घटः वर्तते एषः नाम एषः शुक्लः घटः वर्तते एषः नीलः घटः वर्तते इत्यादौ अतः तत्र जातेः अप्राधान्यं भवति इति कथयति कुतः इति चेत् अग्रे कथयति जात्याश्रय सकल व्यक्ति अनुपस्थापकत्वाद् इति शुक्लाः घटाः इति यदा तत्र पदान्तर समभिव्याहारः कृतः तर्हि सकल व्यक्तीनां ग्रहणं न भवति याः व्यक्तयः शुक्लाः वर्तन्ते अथवा ये घटाः शुक्लाः वर्तन्ते तेषाम् एव शुक्लानां घटानां तत्र ग्रहणं भवति न तु अखिलानामपि घटानां तत्र ग्रहणं भवति एतच्च कदा पदान्तर समभिव्याहारद्वारा एवं खलु अतः जात्याश्रय सकल व्यक्ति अनुपस्थापकत्वात् अत्र जातेः अप्राधान्यं भवति यत्र तो जातिः सर्वासामपि व्यक्तीनां तत्र उपस्थापनं करोति अथवा बोधं करोति तदा तस्याः जातेः प्राधान्यं भवति प्राधान्यविवक्षा क्रियते यदा तु पदान्तर समभिव्याहारवशात् केषाञ्चन एव तत्र ग्रहणं कार्यते तत्र व्यक्तेः प्राधान्यं भवति इति कश्चन विषयः अत्र अवगन्तव्यः अस्माकं प्रकृते प्रचलितस्य उदाहरणस्य अवगमनाय नाम जातेः प्राधान्यं कथम् अप्राधान्यं च कथं जातेः प्राधान्यं क्व व्यक्तेः च प्राधान्यं क्व इति तस्यादित उदात्तमर्धहरस्वम् इति सूत्रे कैयटे स्पष्टं तत्र कैयटाचार्येण महाभाष्यस्य व्याख्यात्रा तत् सूत्रे प्रतिपादितं वर्तते तस्यादित उदात्तमर्धहरस्वम् इति विस्तरार्थम् अथवा इतोपि तत्र जिज्ञासाशमनाय तत्र गत्वा कैयटमपि पठितुं वयं शक्नुमः भवतु तर्हि एतावता किं फलितम् एतावता अस्माभिः जातेः प्राधान्यं कथं भवति व्यक्तेश्च वा प्राधान्यं कथं भवति इति विषयः कश्चन चर्चितः ततः अग्रे कथयति ततः अस्माकं यः प्रकृतप्रसङ्गः आरब्धः वर्तते तं प्रसङ्गं प्रति आगच्छति किं कथयति ततश्च फलत्वव्याप्यया बदरत्वजात्या पूर्वमुक्तं खलु बदर्याः फलं बदरम् आमलक्याः फलम् आमलकम् तत्र विद्यमानौ यौ शब्दौ स्तः बदरशब्दः अपि च आमलकशब्दः फलत्वव्याप्य जातिविशेषवाचिनौ तौ स्तः इति अस्माभिः पूर्वं प्रतिपादितं खलु तत्रैव गत्वा पुनः तत्र सम्बन्धं संस्थाप्य कथयति ततश्च फलत्वव्याप्यया बदरत्वजात्या नाम फलत्वव्याप्या या वर्तते फलत्वेन व्याप्या या वर्तते का बदरत्वजातिः अथवा आमलकत्वजातिः अथवा बदरत्वजात्या आमलकत्वजात्या च अविशेषात् तदाश्रय सकल व्यक्त्युपस्थितौ या बदरत्वजातिः वर्तते या आमलकत्वजातिः वर्तते सा जातिः अविशेषात् नाम विशेषाभावात् तदाश्रय सकल
इत्युपस्थितौ नाम तस्याः जातेः आश्रयभूताः वर्तन्ते याः व्यक्तयः तासु सर्वासु अपि व्यक्तिषु तद्बदरत्वजातेः अपि च आमलकत्वजातेः उपस्थितिः जायते। यथा घटत्वस्य घटत्वरूपिण्याः जातेः सर्वासु अपि घटव्यक्तौ उपस्थित्य जातेः तत्र प्राधान्यं यथा स्वीकृतं तद्वत् प्रकृते अपि फलत्वजातिः फलत्वरूपिणी जातिः बदरत्वरूपिणी च या जातिः सा जातिः तत्तद् व्यक्तिषु तत्तत् सर्वासु सकलासु अपि व्यक्तिषु उपस्थिता भवति इति कृत्वा अत्र जातेः प्राधान्यं भवति। प्राधान्यात् जातिरप्राणिनाम् इत्यनेन सूत्रेण एकवद्भावः भवति। अतः बदरामलकम् इति एकवद्भावः अस्माभिः क्रियते। एवं खलु। अपि च अत्र स्मर्तव्यं द्रव्यवाचकानां विषये इदम् उच्यमानं वर्तते। समीचीनम्। अपि च तत्र द्रव्यजातीयानाम् एव अत्र एकवद्भावः भवति इति तु अस्माभिः स्पष्टीकृतः एव अस्ति विषयः। समीचीनं। पूर्वं नाम गुणजातीयानाम् इदन्न भवति क्रियाजातीयानां च इदन्न भवति इति। समीचीनम्। अस्तु। तर्हि इति एकवद्भावः भवति। तर्हि एकवद्भावपक्षीयः प्रयोगः लभ्यते बदरामलकम् इति। अग्रे कथयति किं द्रव्यविशेषयति। मूले पश्यन्तु। द्रव्यविशेषविवक्षायां तु बदरामलकानि इति तत्र अग्रे कथयति। आरण्यानि बदरामलकानि इत्यादौ नाम इमानि बदरामलकानि आरण्यानि वर्तन्ते। अरण्ये भवानि आरण्यानि अंद्रे अरण्ये भवन्ति तानि आरण्यानि। बदरामलकानि इत्यादौ फलत्व व्याप्य बदरत्व आमलकत्वादिजातिभ्याम् आमलकत्वादिजातिभ्यः आदि शब्दः यदि प्रयुक्तः तर्हि तो जातिभिः इति वक्तव्यम्। अथवा फलत्वव्याप्य बदरत्व आमलकत्वजातिभ्याम् इति वक्तव्यम्। आदिशब्दः योजितश्चेत् तर्हि तत्र तु आदिशब्देन अन्याः अपि जातयः ग्राह्यः। अतः अयं प्रयोगः व्याख्यातुः चिन्तनीयः। बदरत्वादि आमलकत्वादि जातिभिः इति वक्तव्यम्। आदिशब्देन तु बहुत्वं गम्यते खलु। अस्तु भवतु। नाम यथा व्याख्याता कथयन् अस्ति तद्वत् वाक्यम् अवगच्छामः सद्यः। आरण्यानि बदरामलकानि इत्यादौ फलत्वव्याप्य बदरत्वामलकत्व नाम तत्र फलत्वव्याप्य यद् बदरात् किं फलत्वव्याप्य बदरत्व आमलकत्वादिजातिभ्याम् खलु आरण्यत्वादि विशेषित कतिपय व्यक्तीनाम् एव उपस्थितिः भवति। यथा शुक्लाः घटाः पूर्वं विचारः कृतः। शुक्लाः घटाः इति उच्चार्यते सति अखिल व्यक्तीनां ग्रहणं न भवति, परन्तु तासामेव व्यक्तीनां ग्रहणं भवति याः व्यक्तयः शुक्लत्वं भजन्ते। शुक्लाः याः व्यक्तयः वर्तन्ते तद्वद् प्रकृतेऽपि कश्चन प्रयोगः अस्ति। कः प्रयोगः? इमानि बदरामलकानि आरण्यानि वर्तन्ते, अरण्ये भवानि वर्तन्ते। तर्हि एवं रीत्या उच्चारिते सति तत्र फलत्वव्याप्या या जातिः वर्तते तत्र बदरत्वम् आमलकत्वं च ताभ्यां जातिभ्याम् आरण्यत्वादि विशेषित कतिपय व्यक्तीनामेव उपस्थितिः। नाम इमानि आरण्यानि एव बदराणि, आरण्यानि एव आमलकानि इति। तर्हि एवम् उच्चारिते सति अन्यानि यानि आमलकानि सन्ति नाम यानि अरण्ये न भवानि, अरण्ये न जातानि परन्तु ग्रामादिषु जातानि वर्तन्ते, अपि च आमलकानि वर्तन्ते यानि अरण्ये न जातानि ग्रामादिषु जातानि वर्तन्ते, तेषां तु तर्हि ग्रहणं न भविष्यति। तद्गतव्यक्तीनां तु ग्रहणं तर्हि न भविष्यति। आरण्यानि यानि बदराणि सन्ति, आरण्यानि यानि आमलकानि च सन्ति, तद्गतव्यक्तीनामेव ग्रहणं भविष्यति। तदेव अग्रे कथयति किं ग्राम्याणां व्यक्तीनाम् अनुपस्थितेः तयोः जात्योः अप्राधान्यात् नायम् एकवद् भावः इत्यर्थः। अर्थात् तदेव यत्र जातिः सकल व्यक्तिषु
उपतिष्ठते यत्र जात्या सर्वासाम् अपि व्यक्तीनां ग्रहणं कार्यते तत्र जातेः प्राधान्यं यत्र जातिः सकलाः व्यक्तिः न ग्राहयति पदान्तर समभिव्याहार द्वारा इति अस्माभिः यथा शुक्लाः घटाः इत्यत्र दृष्टं तत्र जातेः प्राधान्यं न भवति परन्तु व्यक्तेः प्राधान्यं भवति इति कश्चन अस्माकं पक्षः वर्तते काचित् अस्माकम् अवधारणा वर्तते अतः तद्वद अत्रापि इमानि बद्राणि अथवा इमानि आमलकानि तत्र आरण्यानि वर्तन्ते इति उक्ते सति तत्र ग्राम्याणां बद्राणाम् अथवा ग्राम्याणाम् आमलकानां तु ग्रहणं न सम्भवति खलु अतः जात्या तत्र सर्वाः सकलाः अपि व्यक्तयः बद्राणि आमलकानि इति प्रयोगे कृते सति तत्र क्षन्तव्यः आरण्यानि आमलकानि अथवा आरण्यानि बद्राणि इत्यत्र आरण्यानि इति पदसमभिव्याहारद्वारा पदान्तर समभिव्याहारद्वारा सकल बद्रत्वस्य अथवा सकल आमलकत्वस्य ग्रहणाभावे जातेः तत्र अप्राधान्यं भवति अतः एतादृश अप्राधान्ये सति तत्र जातिरप्राणिनाम् इति सूत्रस्य उपस्थितिः अपि न भवति तथा च अत्र एकवद्भावः अपि न भवति एकवद्भावः नास्ति यदि समाहारोऽपि न भवति इति चेत् तत्र इतरेतरयोगद्वन्द्वः एव भवति अतः बदरामलकानि इति प्रयोगः भवति इत्यर्थः एवञ्च युक्त्या अत्र प्रयोगद्वयमपि साध्यते अतः तदेव तत्र जाति प्राधान्ये सत्येव अयम् एकवद्भावः मन्तव्यः एवमेव भवन्तः धानाशष्कुली इति यः प्रयोगः पूर्वं कृतः वर्तते तत्रापि एतादृशी विवक्षा कर्तुं शक्यते तत्र यदि पदान्तर समभिव्याहारम् अहं करोमि यथा इमाः धानाः तत्र गृहस्य पाकशालायां निर्मिताः अथवा नाम इदं धाना शष्कुली इमाः धानाः अथवा इमाः शष्कुल्यः गृहस्य पाकशालायां निर्मिताः वर्तन्ते इमाः धानाः अथवा इमाः शष्कुल्यः बहिः आपणे निर्मिताः ततः आनीताः वर्तन्ते उभयोः कश्चन वर्णभेदः वर्तते बहिर्भागात् आनीताः धाना शष्कुल्यः किञ्चित् बभ्रुवर्णीयाः दृश्यन्ते गृहे निर्मिताः धानाशष्कुल्यः किञ्चित् कृष्णवर्णीयाः दृश्यन्ते इति कृत्वा यदा तत्र पदान्तर समभिव्याहारं कुर्मः तदा तु तत्र व्यक्तिविशेषस्य ग्रहणात् द्रव्यविशेषविवक्षायां तत्र इतरेतरयोगद्वन्द्वः अपि भवितुम् अर्हति अतः धानाशष्कुल्यः इत्यपि तत्र प्रयोगः कर्तुं शक्येत परन्तु तत्र वैलक्षण्यं तु प्रतिपादनीयं वैलक्षण्य यथा इमानि बद्राणि इमानि आरण्यानि बद्राणि आमलकानि च इमानि सामान्येन सर्वाणि अपि बद्राणि आमलकानि च तद्वद् प्रकृतेऽपि धानाशष्कुल्यः सामान्येन सर्वासामपि व्यक्तीनां विवक्षा व्यक्तिषु तत् धानात्तु जातेः शष्कुलित्तु जातेः विवक्षा चेत् तर्हि तत्र एकवद्भावः भवति परन्तु द्रव्यविशेषविवक्षा चेत् तर्हि तत्र समाहारद्वन्द्वः अपि कर्तुं शक्यते इति कश्चन विचारः प्रकृते प्रतिपादितः कथयति अग्रे व्याख्याता किं कथयति चेत् क्षीरोदके सम्पृक्ते इति अन्तादिवत्सूत्र भाष्य प्रयोगः अत्र लिङ्गम् कथं भवता नाम एतावान् सिद्धान्तः भवता प्रतिपादितः परन्तु एतावत् सिद्धान्ते कुतः किं भवान् नाम जातिप्राधान्ये एव अयम् एकवद्भावः भवति अप्राधान्य न भवति इति कथम् उच्यते इति चेत् यतः वयं तु शब्दप्रामाणकाः भवामः शब्दप्रमाणकाः वयं भवामः परन्तु शब्दस्य अपि प्रमाणम् अस्माभिः तत्र ऋषिसम्मतिद्वारा एव स्वीक्रियते अतः ऋषेः अपि तत्र सम्मतिः वर्तते कुतः ऋषिकृतः तादृशः प्रयोगः दृश्यते पश्यन्तु क्षीरोदके सम्पृक्ते इति
तर्हि क्षीरोदके इत्यत्र इतरेतरयोगद्वन्द्वः यः कृतः अप्राणिवाचकयोः शब्दयोः सतोः अपि, तर्हि तत्र द्रव्यविशेषविवक्षां पुरस्कृत्य एव तत्र इतरेतरयोगद्वन्द्वः क्षीरोदके क्षीरञ्च उदकञ्च इति स्वीकृतः। यदि तत्र जातेः प्राधान्यं स्वीकृतं स्यात्, क्षीरे क्षीरत्वजातेः उदके उदकत्वजातेः यदि प्राधान्यं स्वीकृतं स्यात् तर्हि तु क्षीरोदकं सम्पृक्तम् इत्यपि वक्तुं शक्यते। परन्तु भाष्यकारस्य एतेन प्रयोगेन ज्ञायते यत् द्रव्यविशेषविवक्षायां तत्र जातेः अप्राधान्यं जायते, व्यक्तेः प्राधान्यं भवति इति कृत्वा तत्र इतरेतरयोगद्वन्द्वः अपि भवितुम् अर्हति इत्यादि इति अन्तादिवच्च इति सूत्रभाष्यप्रयोगः अत्र लिङ्गं भवति इत्यर्थः। एवञ्च एतावान् विषयः अस्मिन् सूत्रे भवति। अस्य च अत्र एतदेव अवगन्तुं प्रयत्नं कुर्वन्तु। एतया व्याख्यया यदि किञ्चित् विषयः क्लिष्टः जातः तर्हि अन्यामपि व्याख्यां सरलां काञ्चित् भवन्तः भाषान्तरे विद्यमानामपि पठितुं शक्नुवन्ति। किमपि नावगम्यते तर्हि एतत्तु अवश्यम् अवगन्तव्यं। जातेः प्राधान्ये सत्येव तत्र एकवद्भावः, अप्राधान्ये सति एकवद्भावः न। तत्र प्राधान्यं कथं भवति, अप्राधान्यं च कथं भवति इति विषयद्वयमेव अत्र अस्माभिः ग्राह्यं वर्तते। अनयोः द्वयोः विषयोः ग्रहणं यदि जातं तर्हि तु तत्र क्लेशः एव न भवति। भवतु नाम एतावता एतत् सूत्रगतं विचारं परिसमाप्य वयम् इदानीं सूत्रान्तरे प्रविशामः, अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति विशिष्टलिङ्गो नदीदेशो ग्रामाः। व्याख्याता कथयति अग्रामाः इति छेदः। अग्रामः इति पदच्छेदं, नाम एवं रीत्या तत्र पदच्छेदः कर्तव्यः। देशो ग्रामाः इति पदच्छेदः नास्ति, परन्तु देशः अग्रामाः इत्येवं पदच्छेदः अस्ति। अस्तु, वयं समग्रस्यापि सूत्रस्य पदच्छेदं पश्यामः। तत्र विशिष्टलिङ्गः इति प्रथमा विभक्तेः एकवचनम् अस्ति। नदी इति अपि प्रथमान्तं वर्तते, देशः इत्यपि प्रथमान्तं वर्तते, अग्रामाः इति प्रथमा विभक्तेः बहुवचनं वर्तते। विशिष्टलिङ्गः इत्यत्र बहुव्रीहिः वर्तते। कथं विशिष्टम् अर्थात् भिन्नं, विशिष्टम् इत्यस्य भिन्नार्थः भवति, भिन्नम् इति अर्थः भवति। तद्वयम् अग्रे प्रतिपादयिष्यामः, व्याख्याता कथयिष्यति। भिन्नार्थः कथं, कस्य, विशिष्ट इति शब्दस्य। विशिष्टम् अर्थात् भिन्नं लिङ्गं यस्य सः विशिष्टलिङ्गः। अग्रामः, न ग्रामाः अग्रामाः, न तत्पुरुषसमासः भवति। द्वन्द्वश्च प्राणिदूर्यसेनाङ्गानाम् इत्यतः द्वन्द्वः इत्यनुवर्तते। अपि च एकवचनं, द्विगुरेकवचनम् इत्यस्मात् एकवचनम् इत्यनुवर्तते। सूत्रार्थकरणप्रपञ्चं प्रविशामः। अग्रामाः इति छेदः इत्युक्तमेव व्याख्याता अग्रे कथयति व्यत्ययेन बहुत्वे एकवचनम्। क्व विशिष्टलिङ्गः इत्यत्र यदेकवचनं श्रूयते, नदी इत्यत्र एकवचनं श्रूयते, देशः इति एकवचनं श्रूयते। व्यत्ययेन अत्र बहुत्वार्थे एकवचनं प्रयुक्तं वर्तते खलु। तर्हि अत्र येषु त्रिषु एकवचनमुक्तम्, अग्रामाः इत्यत्र बहुवचनमुक्तम् इति चेत् कथमेवम् इति चेत् अत्र ऋषिः स्वतन्त्रः। लाघवदृष्ट्या व्यत्ययं कर्तुम् अथवा
बहुत्वेन अग्रामाः एवं रीत्या वक्तुं ऋषिः अत्र स्वतन्त्रः वर्तते। किमर्थं बहुत्वं नाम विशिष्टलिङ्गाः, नद्यः, देशाः, परन्तु कीदृशाः नद्यः, कीदृशाः देशाः इत्युक्ते अग्रामाः देशाः अग्रामाः इत्यनेन उभाभ्यां सह सम्बन्धः अस्ति वा न वा नदी इत्यनेन देश इत्यनेन इति तु अग्रे स्पष्टी भविष्यति विषयः। विशिष्टलिङ्गाः सन्ति याः नद्यः, याः देशाः, ये च देशाः। विशिष्टलिङ्गाः नाम भिन्नलिङ्गाः इति बहुत्वार्थः तत्र अपेक्षितः वर्तते। कुतः अपेक्षितः वर्तते तत्सर्वं स्पष्टः अचिराद् विषयः भविष्यति यदा उदाहरणं वयं द्रक्ष्यामः। तर्हि किं कथयति? व्यत्ययेन बहुत्वे एकवचनं। प्रकृते व्यत्ययेन बहुवचने बहुत्वे सति एकवचनत्वं वर्तते इत्यर्थः। अस्तु, इदानीं विशिष्टलिङ्गाः इत्यस्य अर्थः मया उक्तः एव, नाम भिन्नं लिङ्गं यस्य अथवा येषां ते विशिष्टलिङ्गः अथवा विशिष्टलिङ्गाः। समीचीनम्। कथयति वि पूर्वक शिषधातुः भेदे वर्तते। वि उपसर्गपूर्वकः शिषधातुः यः वर्तते सः भेदे वर्तते। भेदे अर्थात् भिन्नत्वे वर्तते इत्यर्थः। कथयति विशेषणं विशेष्येण इत्यादौ यथा। विशेषणं विशेष्येण बहुलम् इति सूत्रं पठितम्। कः तस्य सूत्रस्य अर्थः कृतः? भेद्यं भेदकेन सह समस्यते इति तस्य अर्थः कृतः आसीत्। भेद्यम् अर्थात् यत् किञ्चित् भिन्नं भवति, भिन्नतां भजते। विशेषणं भवति एव तत्र भेदकं। भेदकं भेद्येन विशेषणं नाम भेदकं, विशेष्यं नाम भेद्यं। विशेषणं यद् भवति तद् भवति एव भेदकं। घटः, तस्य कृते विशेषणं प्रयुक्तं नीलः। तर्हि एवं रीत्या विशेषण निवेशद्वारा सः घटः अन्येभ्यः घटेभ्यः भिन्नतां प्राप्नोति, पार्थक्यं प्राप्नोति। भेद्यः कः भवति? घटः भवति। भेदकं किं भवति? घटगतं विशेषणं भवति, नीलत्वादि अथवा शुक्लत्वादि। अतः सः अर्थः कथं ज्ञायते नाम भेदार्थः कथं ज्ञायते नाम तत्र विशेषणम् इति प्रयुक्तं, विशेषणम् इति पदेन ज्ञायते। कुतः? वि उपसर्गपूर्वकः शिषधातुः यः वर्तते सः भिन्नार्थे प्रयुज्यते अथवा भेदार्थे प्रयुज्यते। अतः भेदकं भेद्येन समस्यते इति तत्र उच्यते। क्व? विशेषणं विशेष्येण इत्यादौ। विशिष्टं तर्हि कोऽर्थः? भिन्नम् इत्यर्थः। समीचीनम्। अग्रे तर्हि विशिष्टलिङ्गम् इत्यस्य विग्रहं करोति। पूर्वं कृतमेव, व्याख्यानुसारं गच्छन्तः स्मः अतः पुनः उच्यते। विशिष्टं लिङ्गं येषाम् इति विग्रहः। ते विशिष्टलिङ्गाः। एकत्वं बहुत्वार्थे प्रयुक्तं वर्तते इति उक्तमेव व्यत्ययबलात्। व्यत्ययम् अस्माभिः पूर्वं बहुधा चर्चितम्, अग्रेपि चर्चयिष्यते। व्यत्ययो बहुलमित्यत्र भवतु। ततः कथयति तथा च ग्रामवाचकभिन्नाः। तत्र निषेधोऽपि उक्तः वर्तते खलु, अग्रामाः इति। अतः ग्रामवाचकभिन्नाः भिन्नलिङ्गकाः। ग्रामवाचकभिन्नाः इति अर्थः विशिष्टलिङ्गः इति शब्देन नागतः। तत्र तु विद्यमानेन नय इति प्रतिषेधेन आगतः। न ग्रामाः अग्रामाः, तस्मात् अयमर्थः आगतः। कः? ग्रामवाचकभिन्नाः। तद्भिन्नं तत्सादृश्यम् इत्यपि अर्थः भवति खलु नयः। अतः अग्रामाः अर्थात् ग्रामवाचकभिन्नाः सन्ति के
इत्येतत् भिन्नलिङ्गकाः नदीवाचिनः देशवाचिनश्च कथयति। ग्रामवाचक भिन्नाः भिन्नलिङ्गकाः ये नदीवाचिनः ये देशवाचिनश्च तेषां द्वन्द्वे एकवत् स्यात् इति लभ्यते। नाम अत्र द्वन्द्वसमासः कर्तव्यः वर्तते, द्वन्द्वसमासे एकवद्भावः कर्तव्यः वर्तते, परन्तु केषां शब्दानां सः विषयः अवगन्तव्यः। नाम नदीवाचकाः ये शब्दाः वर्तन्ते तेषां शब्दानाम् एकवद्भावः कर्तव्यः, परन्तु का अपेक्षा वर्तते चेत् तत्र द्वन्द्वे समानं लिङ्गं न स्यात्। एकं पदं पुल्लिङ्गे अस्ति चेत् अपरं स्त्रीलिङ्गे अपेक्षितम्, एकं पदं स्त्रीलिङ्गे चेत् अपरं पदं नपुंसकलिङ्गे अपेक्षितम्। एवमेव देशवाचकानाम् अपि एकवद्भावः कर्तव्यः वर्तते द्वन्द्वे, परन्तु सः एकवद्भावः तदा एव यदि तस्मिन् द्वन्द्वे एकः देशवाचकः शब्दः पुल्लिङ्गे अस्ति चेत् अपरः देशवाचकः शब्दः नपुंसकलिङ्गे अथवा स्त्रीलिङ्गे अपेक्षितः, समानलिङ्गः नापेक्षितः। समीचीनम्। अपि च सः नदीवाचकः शब्दः सः च देशवाचकः शब्दः ग्रामवाचकः न स्यात्। संयोगवशात् स एव शब्दः ग्रामार्थे अपि प्रयुक्तः न स्यात् इति एताः अपेक्षाः अस्य सूत्रस्य वर्तन्ते। अतः तेषां द्वन्द्वे एकवद् भावः भवति, एकवत् स्यात् इति लभ्यते। नाम एतादृशः अर्थः लभ्यते इति तदाह किमाह ग्रामवर्जेति। मूले पश्यन्तु किम् ग्रामवर्ज नदीदेशवाचिनां। समीचीनम्। ग्रामवर्ज नदीदेशवाचिनां भिन्नलिङ्गानां समाहारे द्वन्द्वे एकवत् स्यात् इति। सूत्रस्य अर्थः व्याख्यातः सरलतया उक्तः एव, अस्माभिः अपि विचारितः अस्ति, मन्ये सूत्रार्थः अस्माभिः अवगतः। समीचीनम्। किं कथयति? समाहारे द्वन्द्वे इत्युक्तम्। कथम् अयम् अर्थः आगतः इत्येतत् पूर्वं विस्तरेण चर्चा कृता वर्तते। अत्र स्मारयन् अस्ति, स्मारणाय अत्र मध्ये ज्ञात्वा लिखितवान्। किं समाहारे द्वन्द्वे, यद्यपि एषा स्पष्टता अस्माकं द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यत्रैव जाता वर्तते। द्व्यूरेकवचनम् इत्यत्र समाहारे एषा व्यवस्था अपेक्षिता इति यद्वार्तिकम् उक्तं तस्य वार्तिकस्य अत्रापि अस्मिन् एकवत् प्रकरणे सर्वत्रापि अनुवर्तनं भवति। तदेव समारयति। किम् एकत्वविधेः फलाभिप्रायम् एतत्। नाम एकत्वविधेः फलं किम्? एकत्वविधेः फलमिदमेव। नाम तत्र द्व्यूरेकवचनम् इति सूत्रानन्तरं यत् सूत्रं वर्तते, किम् द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इति सूत्रादारभ्य इतः अग्रे 15 सूत्राणि यानि वर्तन्ते तेषु सर्वेषु यद् एकत्वं विहितं वर्तते, येषाञ्च शब्दानाम् एकत्वं विहितं वर्तते, तत्र समाहारद्वन्द्वः एव भवति इति क्वचित् युक्त्या अस्माभिः इतरेतरयोगः अपि प्रतिपादितः। तत्र जातेः अविवक्षायां यथा गतसूत्रे सः भिन्नः विषयः, अन्यथा सर्वैः अपि एतैः सूत्रैः तत्र समाहारद्वन्द्वे एव एकवद्भावः भवति इति। अतः एकत्वविधेः फलाभिप्रायम् एतत्। तत्र नाम एकत्वविध्यारम्भसामर्थ्यात् एतादृशः अर्थः उच्यते। पूर्वं चर्चितः अस्ति अयं विषयः। कुतः? यतः तत्र समाहारस्य एकत्वात् स्वतः एव सिद्धत्वात्, समाहारस्य एकत्वस्य स्वतः एव सिद्धत्वात् पुनः एकवद्भावः व्यर्थः स्यात् खलु। अतः व्यर्थं सत् इदम् एकवद्भावविधायकं प्रकरणम् इदं ज्ञापयति यत् प्रकृते येषाम् एकवद्भावः उक्तः वर्तते तेषां द्वन्द्वः वक्तव्यश्चेत् समाहारः एव, न तु इतरेतरः इति खलु कथयति। अस्य एकवद्भावप्रकरणस्य समाहारे एव द्वन्द्वः इति नियमार्थतायाः अनुपदमेव उक्तत्वात्। एषः नियमः अस्माभिः अनुपदमेव प्रतिपादितः द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यत्र एकवद्भावारम्भसमये। समीचीनं भवतु इति स्मारणाय
तत्र मध्ये समाहारे द्वन्द्वे इत्युक्तवान्। सर्वत्र न वदिष्यति, परन्तु समारणाय नाम एषः विषयः भवद्भिः सर्वत्र अवगन्तव्यः इति। क्वचित् वदिष्यति, क्वचित् न वदिष्यति इति भवतु। उदाहरणे प्रविशामः। सूत्रार्थः अस्माकं बुद्धौ वर्तते। इदानीम् उदाहरणे तस्य प्रवृत्तिः कर्तव्या वर्तते। किं कथयति? मूले उदाहरणं किम् अस्ति? उद्ध्यश्च इरावती च। उद्ध्यश्च इरावती च उद्ध्येरावति इति कथयति। उद्ध्यो नाम नदविशेषः इति। इरावती नाम काचिन्नदी, एवं खलु? उद्ध्यः नाम नदविशेषः, इरावती काचिन्नदी नाम नदः नदी। अनयोः भेदः कः? वस्तुतः भेदः महान् नास्ति। नदः पुल्लिङ्गे उपयुज्यते। नद्याः यथा आकारः वर्तते तद्वद् आकारे एव यत्र जलप्रवाहः जायमानः भवति सः नद शब्देन व्यवह्रियते पुल्लिङ्गे। इरावती नदी यः शब्दः वर्तते सः शब्दः स्त्रीलिङ्गेन व्यवह्रियते इति। उभयोः भेदः तु शब्दगतः एव, तावदेव। कथयति उद्ध्यो नाम नदविशेषः, इरावती नाम काचिन्नदी। अग्रे कथयति तयोः नदीविशेषवाचकत्वात् एकत्वम्। सूत्रे किमुक्तम्? नदीत्वं। सूत्रे नदीदेशो ग्रामाः इत्युच्यते खलु? अतः कुतः? यथा नदशब्दः अपि नदीवाचकः वर्तते, नदीशब्दस्तु नदीवाचकः अस्ति एव। कुतः? अग्रे कथयति नदीशब्देन नदस्यापि ग्रहणात्। कथं नदशब्दः नदीवाचकः वर्तते इत्येतत् नदीशब्देन, नदी इति शब्देन नदस्यापि ग्रहणं भवति। कथं? प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इत्यनेन। सूत्रे नदी इति प्रातिपदिकं पठितं। नदी यद्यपि पदं पठितं, परन्तु तस्य मूलप्रातिपदिकं किं, शब्दः कः इत्येतत् नदी इति शब्दः वर्तते। अतः कृत्वा तत्र प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणमिति नियमात् तत्र नदस्यापि ग्रहणं भवति इति कथयति। अन्यथा भिन्नलिङ्गत्वासम्भवात् इति भावः। भिन्नलिङ्गसत्त्वासम्भवादिति भावः। अन्यथा भिन्नलिङ्गत्वस्य असम्भवः स्यात्। अस्माकं कृते नदीवाचकः शब्दः अपेक्षितः वर्तते। स च शब्दः भिन्नलिङ्गे भवतु, तदा एव तत्र समाहारः, तदा एव तत्र एकवद्भावः भवति इति। तर्हि कश्चन नदविशेषः वर्तते, तस्य नदविशेषस्य नाम वर्तते उद्ध्यः इति। काचित् नदी वर्तते, तस्याः नद्याः नाम वर्तते इरावती इति। उद्ध्यः इति पुल्लिङ्गे वर्तते। कुतः? यतः सः नदः वर्तते। नदः नाम नदीविशेषः एव। इरावती स्त्रीलिङ्गे वर्तते। कुतः? यतः सा काचित् नदी वर्तते इति। अतः उभयोः अपि लिङ्गभेदः वर्तते। उद्ध्यः इति पुल्लिङ्गे वर्तते, इरावती इति स्त्रीलिङ्गे वर्तते। अतः अत्र उभयोः अपि एकवद्भावः भवति। कुतः? विशिष्टलिङ्गत्वं वर्तते। विशिष्टलिङ्गत्वं नाम भिन्नलिङ्गत्वं वर्तते। अतः उद्ध्यश्च इरावती च तयोः समाहारः उद्ध्येरावति इत्युच्यते। समीचीनम्। समासः प्राग्संज्ञा सुब्लुक् उद्ध्येरावति गुणः भवति मध्ये। उद्ध्येरावती इति लभ्यते। उद्ध्येरावती इत्यत्र तत्र समाहारः भवति, एकत्वं भवति। एतेन एकत्वे सति किच समाहारे एव इदम् एकत्वं भवति। नियमः प्रतिपादितः अस्ति तन्नियमवशात्। किञ्च तत्र सनपुंसकमित्यनेन सूत्रेण नपुंसकत्वं भवति। नपुंसकत्वं भवति तदा ह्रस्वनुपुंसके प्रातिपदिकस्य इत्यनेन अस्य प्रातिपदिकस्य ह्रस्वत्वं भवति। ह्रस्वत्वे सति तत्र किं लभ्यते? ह्रस्वः इकारः लभ्यते। उद्ध्येरावति इति।
एतादृशः प्रयोगः अस्माभिः पूर्वमपि साधितः, धानाश्रष्कुलि इति। ततः सुप्रत्ययः आयाति, तस्य लोपः भवति। अतः उद्धेरावति इत्येव तत्र नपुंसकाच्च इत्यनेन लोपः भवति, उद्धेरावति इत्येव लभ्यते। समीचीनम्। उद्ध्यः नाम तद्विषये भवन्तः एकः प्रसिद्धः ग्रन्थः मया अत्र परामर्श्यते, पाणिनिकालीन भारतवर्ष इति केनचित् विदुषा ग्रन्थः लिखितः वर्तते, सः पठनीयः। प्रथमावृत्तिग्रन्थे तत्र पादटिप्पणी दत्ता वर्तते हिन्दीभाषया, नाम तत् पठितुं शक्नुमः वयं तत्र गत्वापि। उद्ध्य का वर्तमान नाम ऊझ है, अद्यत्वे सः ऊझ इति नाम्ना व्यवह्रियते। क्व सः प्रान्तः अथवा सः नदः क्व वर्तते इत्यत्र यस्य अद्यत्वे ऊझ इति व्यवहारः वर्तते, कथयति यह जम्मू प्रांत के जसरोटा जिले में होती हुई कुछ दूर पंजाब में बहकर गुरुदास जिले में रावी के दाहिने किनारे पर मिल गई है। इरावती वर्तमान रावी का नाम है। पश्यन्तु, वस्तुतः उद्धेरावती इति कस्य स्थलस्य नाम, यत्र उद्ध्यः इत्याख्यः नदः, इरावती इत्याख्या च नदी यस्मिन् स्थाने आगत्य मिलति, उभयोः यत्र आगत्य समाहारः भवति, मेलनं भवति, समूहः जायते, तत् स्थानं भवति उद्धेरावति। तद् यदि भवन्तः तद् इतिहासदृष्ट्या लेखकेन उत्तमम् अध्ययनं कृतं वर्तते। जम्मू प्रान्ते इदं भवति, जसरोटा इत्याख्यं मण्डलं वर्तमाने वर्तते, ततः सः नदः आरभ्यते। अतः कुछ दूर जाकर के पंजाब में बहकर, अर्थात ततः आरभ्यते, पंजाब क्षेत्रम् आगत्य मिलति। तत्र अपि एकं मण्डलं वर्तते गुरुदासपुरम् इति। गुरुदासपुरे तदेव अस्माकं सिक्ख गुरूणां भूमिः भवति, गुरुद्वारम् अपि भवति। तज्जिल्लायाम् आगत्य काचित् रावी नदी तत्र भवति। रावी अर्थात् अद्यतन इरावती इति नद्याः नाम भवति रावी इति। रावी के दाहिने किनारे पर, नाम तस्याः दक्षिणतः एव तत्र ऊझ नदी आगत्य मिलति। ऊझ नाम उद्ध्यः इत्याख्यः नदः आगत्य तत्र मिलति। अतः तत् स्थानस्य नाम वर्तते किम्, इरावती, उद्धेरावती इति। कुतः, यतः उभयोः अपि तत्र समाहारः नाम मेलनं जायते। अतः यदि भवन्तः कदाचित् भारतस्य भ्रमणं कुर्वन्ति, उत्तरभारते जम्मू प्रान्ते पञ्जाबादिषु यदि भवन्ति, तर्हि तत्समये भवन्तः विशिष्टलिङ्गो नदीदेशो ग्रामाः इति सूत्रस्थम् उद्धेरावती इति उदाहरणं स्मर्तुं शक्नुवन्ति। ऐतिहासिकदृष्ट्या अपि तत्र शास्त्रस्य समन्वयनं भवति। अस्तु, भवतां स्पष्टतार्थम् इदम् उक्तं, पुरतः उपस्थितम् आसीत् प्रमाणम् इति कृत्वा। भवतु नाम इति एकम् उदाहरणम् अत्र दृष्टम्। अन्यदुदाहरणं द्रष्टव्यम्। नदीवाचकानाम् एव अग्रिमम् उदाहरणं प्रस्तूयमानं वर्तते ग्रन्थकारेण। तदुदाहरणं किमस्ति चेत्, कथयति मूले व्याख्यात्रा तस्य चर्चा न कृता, अस्माभिः स्वयं तदुदाहरणं पठनीयं। गंगा च शोणश्च, गंगाशोणम् इति। गंगा इति नदी प्रसिद्धः वर्तते, जानीमः वयम्। शोणम् इति या नदी वर्तते, सा नदी अद्यत्वे सोन नदी इति नाम्ना व्यवह्रियते, उत्तरेषु एव क्वचित् वर्तते। अतः गंगा च शोणम् च तयोः समाहारः, ते द्वे नद्यौ यत्र आगत्य मिलतः। गंगा च शोणश्च इति, शोणः इत्याख्यः अपि कश्चन नदः। नदः नदी, अनयोः कश्चन नाम शब्दगतः एव भेदः इति मया उक्तमेव। वस्तुतः यथा नदी दृश्यते तद्वदेव नदोऽपि दृश्यते, परन्तु पुल्लिङ्ग स्त्रीलिङ्गत्वेन व्यवहारः, स च व्यवहारः भाषागतः भवतु। तर्हि गंगा च शोणश्च, गंगा काचिन्नदी, शोणः कश्चन नदः। परन्तु नदीशब्देन नदस्यापि ग्रहणं भवति अत्र इति वयम् उक्तवन्तः स्मः। अतः पुल्लिङ्गस्थस्य शोणस्यापि अत्र ग्रहणं भवति, अतः एव एकवद्भावः भवति खलु, अन्यथा एकवद्भावः एव न स्यात्।
अतः तत्र गंगा च शोणश्च तयोः समाहारः नाम एतद्द्वयमपि यत्र गत्वा मिलति एकत्र यस्मिन् स्थाने अनयोः द्वयोः अपि सङ्गमः भवति तत्स्थानं गङ्गाशोणम् इत्युच्यते। तर्हि तत्र पश्यन्तु भिन्नलिङ्गत्वं वर्तते अर्थात् विशिष्टलिङ्गत्वं वर्तते। गङ्गा इति स्त्रीलिङ्गे, शोण इति शब्दः पुल्लिङ्गे, अतः प्रकृते एकवद्भावः अनेन सूत्रेण भवति। समाहारत्वं भवति, नपुंसकत्वं भवति, सु आगच्छति, तस्य अमादेशे सति गङ्गाशोणम् इति प्रयोगः सिद्ध्यति इत्यर्थः। समीचीनम्। अग्रे इदानीं एतावता नदीवाचकानाम् उदाहरणानि दत्तानि। इदानीम् अग्रे देशवाचकानाम् उदाहरणानि प्रदास्यन्ते। तानि उदाहरणानि वयं तत्र अग्रिमपाठे द्रक्ष्यामः। अद्य तावत् एतावदेव। अत्रैव मङ्गलम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।